शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अधस्त्वामाराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्जिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरसंक्षुद्धैनं भजति भसितो धूलनविधिम् अविद्यानामन्दस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरं दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यपाणिभ्यामभयवरदो दैवदगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रादुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमभिक्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्दः प्रभवति हि मोहाय महताम् धनुपौष्पं मौर्वीं मधुकरमयी पञ्चविशिखाः वसन्तः सामन्दो मलयमरुदायो धनरथः तथाप्येक सर्वं हिमगिरिसुते कामपि कृपाम् अभाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्जीधामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणदशरश्चन्द्रवदना धनुर्बाणान् पाशं स्रणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवदि चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्गनिलयां भजन्ति त्वां धन्याः कतिचन चितानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमभिभित्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विकलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवधिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरभिमूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणापरिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं
कवीन्द्राकल्पन्ते कथमभिविरिञ्जि प्रभृतयः यदा लोकौत्सुक्यादमरललनायान्ति मनसा तभोभिर्दुष्प्रापामभिगिरिशसायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुजकलशविस्रस्तसिजया हठात् त्रुट्यत्काञ्ज्यो विगलितदुकूला युवतयः क्षिदौ 50 द्विसमधिकपञ्चाशदुदगे हुदाशे 62 दिवि 32 मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्राणासत्राणस्फटिकखडिका पुस्तककरां सगृह्णत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा फणितयः कवीन्द्राणां चेद कमलवनबालातपरुचिं भजन्ते ये सन्दः कदिचितरुणामेव भवतीं विरिञ्जि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाजां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति य सकर्ता काव्यानां भवति महदां भङ्गिरुचिभिः वजोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीमरुणिमणिमग्ना स्मरति य भवन्तस्यत्रस्य द्वनहरिणशालीननयनाः सहोर्वश्या कति न गीर्वाणकणिकाः मुखं बिन्दुं कृत्वा कुजयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिदा इत्यधिलघु त्रिलोकीमप्याशु भ्रमयति रवेन्दुस्तनयुगां किरन्दीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव य ससर्पाणान्दर्पं शमयति शगुन्दाधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तडिल्लेखा तन्वी तबनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति य तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्दब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमभिशङ्के कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रं कुटिलशशिचूटालमकुटं जगत्सूते धाता
हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णादि च शिव तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत्पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरो तं समकुटाः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्त्री माहेन्द्री विततिरविसम्मीलितदृशा महासंहारेऽस्मिन् विहरति सदि त्वत्पतिरसौ जभोजल्पशिल्पं सकलमपि मुद्राविरचना गतिप्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विबन्ध्यन्ते विश्वे विदिशदमघाद्यादिविशदः करालं यक्ष्वेलं कबलितवदकालकलना न शम्भोस्तन्मूलं तव जननि ताडङ्गमहिमा किरीडं वैरिञ्जं परिहरपुरकैडभभिदः कठोरे कोटीरे स्खलसि जहिजं भारिमुकुटं प्रणम्रे श्वेतेषु प्रसभमुपयादस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाध्याभिरपितो निषेव्ये नित्ये त्वामहमिति सदा भावयति य किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतः महासंवर्धाग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्या तन्द्रैः सकलमधिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्ध्रैः पशुपतिः पुनस्त्वनिर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्द्रं क्षितितलमवादीतरदिदं शिवशक्तिकाम क्षितिरदरविशीदकिरण स्मरोऽहं स शक्रस्तदनु च परामारहरयः अमीहृल्लेखाभिस्तिसृभिरवसानेषु खडिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैगे नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबन्धाक्षवलयाः शिवाग्नौ जुह्वन्दः सुरभिकृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अदशेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववभुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्तं तबनशशिकोटिद्युतिधरं परं शम्भुं वन्दे
परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुची नाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमभिशिवसमानव्यवसितां ययो कान्त्यायान्त्याः शशिकिरणसारूप्यसरणिं विदूधान्धर्ध्वान्दा विलसति चकोरीव जगति समुन्मीलः संवित् कमलमकरन्दैकरसिकं भजेऽहं सत्वन्द्वं किमपि महदामानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद् गुणमखिलमद्भ्यपय इव स्तव स्वाधिष्ठाने हुदवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महदीं तां च समयां यदा लोके लोकान् दहति महदि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तडित्वन्दं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणन्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्दं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनादाभ्यां चक्ने जनगजननीमञ्जगदिदम् गदैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुदे कीर्तयति य सनीडे यच्छायाचूरणशबलं चन्द्रशकलं धनुषौ नासीरं किमिति न निबध्नाधिधिषणां धुनोदुद्ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये वलमधनवाटीविटपिनां तनोदुक्षेमं नस्तव वदनः सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्दसरणिः वहन्ती सिन्दूरं प्रबलकबरीभारतिमिर द्विषां वृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् हरालै स्वाभाव्यादलिकलभसश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्गेरुहरुजिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जिल्करुजिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिह ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यसन्न्यासादुभयमपि सम्भूय च मिथ सुदालेभस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुक्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुरकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं धृतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया
त्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तत् नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबगमगरन्दैकरसिकं कडाक्षव्याक्षेपभ्रमलकलभौ कर्णयुगलम् अमुञ्जन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गादलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा ददितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टि सकरुणा गदे कर्णाभ्यर्णं गरुद इव पक्ष्माणि दधति पुराम्भेदुच्छित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोतं सकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिदे पुनः सृष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनयेदि ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं यादि जगति तवेत्याहुः सन्दो धरणिधरराजन्यतनये त्वदुन्मेषाजातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्गे परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषा शबरिकाः इयं च श्रीर्बन्धच्छदपुटकवाडं कुवलयं जहाति प्रत्यूषे निशि च विकटय्य प्रविशति दृशाद्राघीयस्य दरदलितनीलोत्पलरुजा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालं ते पालीयुगलमकराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अभाङ्गव्यासङ्गो दिश दिशरसन्धानधिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताडङ्गयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सञ्चितवते सरस्वत्याः
सूक्तिरमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघाचलितशिरस कुण्डलगणो क्षणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। असौ नासावंशस्तु हि न गिरिवंशध्वजपटि त्वदीयो नेदीयः फलदु फलमास्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायास्तव सुददिदं दच्चतरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलञ्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्जुजडिमा अदस्ते शीतांशोरमृतलहरीमम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिगधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडनजबा जबा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डां शत्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मादस्तव वदनताम्बूलकबलाः विभञ्ज्या गायन्ती विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्द्रीकलरवां निजां वीणां वाणी निजुलयदि चोलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्दं गिरिसुते कथं कारं भ्रूमस्तव चुबुकमौपम्यरहितं भुजाश्लेषा नित्यं पुरदमयिदु कण्डकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वदश्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेघास्तिस्रो गदिगमगगीतैकनिपुणे विवाहव्यानन्दप्रगुणगुणसङ्ख्याप्रधिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीमृद्वीनां तव भुजलतानां चदसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौदिवदनैः नखेभ्यः सन्द्रस्यन् प्रथममदनादन्दकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नघानामुद्योतैर्नवनलिनरागं विहसदां कराणां ते कान्तिं कथय कथयामः
कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडलक्ष्मीचरणतललाक्षारसचणं समं देवि स्कन्दद्विभवदनपीदं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनगः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजाममृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न कपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावद्याभि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्तामणिभिरमलां हारलतिकां कुजाभोगो बिम्बाधररुचिभिरन्धशबलितां प्रतापव्यामिश्रां पुरदमयिदु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयःपारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीडेन वपुषा गभीरे ते नाभिसरसि कृतसङ्गो मनसि च समुत्तस्तौ तस्मादजलतनये धूमलतिका जनस्तां जानीते जननि तव रोमावलिरिति यदेतत् काळिन्दीतनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुजकलशयोरन्तरगतं तनूभूतं व्योमप्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलकशनगैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुजौ सद्य स्विद्यत्तडघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रादुम्भङ्गादलमिति वलग्नं तनुभुवा त्रिधा नद्धं देवि त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षिदितरपदीः पार्वती निजात् निदम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अधस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं निदम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमपि
पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निशङ्कौ जङ्घेते विषमविशिखो बाडमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नगाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनामूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययो पाद्यं पादः पशुपतिजडाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वागं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवदे असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमधवैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्धशल्यं दहनकृतमुन्मूलितवता तुलाकोडिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमधिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयदच्चित्रमिह किं पदं ते कीर्तीनां प्रभतमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदादाय न्यस्तं दृशति दयमानेन मनसा नखैर्नागस्त्रीणां करकमलसङ्गोजशशिभिः तरूणां दिव्यानां हसद इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्तं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यादुचरणे निमज्जन्मज्जीवः करणचरणषट्चरणताम् पदन्यासक्रीडापरिचयमिवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहदि अधस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलादचक्षाणं चरणकमलं चारुचरिते गदास्ते मञ्जत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिव स्वच्छच्छाया खडितकपटप्रच्छदपडः त्वदीयानां भासां प्रतिबलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां भोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरलमन्दहसिते शिरीषाभाचित्ते दृशतुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रादुं शम्भोर्जयति करुणाकाजिदरुणा कलङ्गकस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरगदकरण्डं निपीडितम् अधस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयदि नूनं तव कृते
पुरारातेरन्तः पुरमसि तदस्त्वचरणयो सपर्यामर्यादा तरलकरणा नाम सुलभा तदा ह्येते नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्दस्थितिभिरणिमाध्याभिरमराः कळत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पदि कैरपिधनैः महादेवं हित्वा तव सति सती नाम चरमे कुजाभ्यामासङ्गः कुरवकतरोरभ्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमवितो हरे पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीयकाभित्वं धुरधिगमनी सीममहिमा महामाया विश्वं भ्रमयति परब्रह्ममहिषि कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसभग्नो विहरते रदे पादिव्रत्यं शिथिलयदि रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूदे चन्द्रोर्पलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्।